ॐ श्रीगुरुभ्यो नमः। శుభోదయం. ఈరోజు మనము జ్ఞానకర్మ సన్యాస యోగం నుండి 16వ శ్లోకం నేర్చుకుందాము. किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा మోక్ష్యసే శుభాత్. భావము: కర్మ అనగా ఏమి? అకర్మ అనగా ఏమి? ఈ విషయమును నిర్ణయించుటలో బుద్ధిమంతులు కూడా మోహితులగుచున్నారు. దేనిని తెలుసుకొని కర్మబంధము నుండి విముక్తి పొందుదువో ఆ కర్మతత్వము నీకు విశదపరుచుచున్నాను. किं किं कर्म कर्म किमकर्मेति किमकर्मेति किं कर्म किमकर्मेति किं कर्म किमकर्मेति कवयोऽप्यत्र कवयोऽप्यत्र मोहिताः मोहिताः कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते तत्ते कर्म कर्म प्रवक्ष्यामि प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि यद् यद् ज्ञात्वा ज्ञात्वा मोक्ष्यसे शुभात् मोक्ष्यसे शुभात् यज्ज्ञात्वा मोक्ष्यसे शुभात् यज्ज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात्। किं किं कर्म कर्म किमकर्मेति किमकर्मेति किं कर्म किमकर्मेति किं कर्म किमकर्मेति कवयोऽप्यत्र कवयोऽप्यत्र मोहिताः मोहिताः कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते तत्ते कर्म कर्म प्रवक्ष्यामि प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि यद् यद् ज्ञात्वा ज्ञात्वा मोक्ष्यसे शुभात् मोक्ष्यसे शुभात् यज्ज्ञात्वा मोक्ष्यसे शुभात् यज्ज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात् यज्ज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे शुभात्। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्।